श्रीगुरुभ्यो नमः हरिः ॐ श्रीमते निगमान्तमहादेशिकाय नमः श्रीमान् वेङ्कटनाधार्यः कवितार्किकेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि श्रीहयग्रीवपञ्जरम् श्रीमते रामानुजाय नमः श्रीहयग्रीवपञ्जरम् अधकल्पं प्रवक्ष्यामि हयग्रीवस्य पञ्जरम् यस्य विज्ञानमात्रेण वाणी गङ्गेव निःसरेत् शुद्धस्फटिकसङ्काशं तुषाराचलसन्निभुम् श्वेतपर्वतसङ्काशम् चन्द्रमण्डलमध्यगम् चतुर्भुजमुदाराङ्गं पुण्डरीकायते क्षणम् शङ्खचक्रधरम् देवम् किरीटमकुटोज्ज्वलम् कौस्तुभोद्भासितो रस्कं वनमाला विराजितं। पीताम्बरधरम् देवं श्रीवत्साङ्कितवक्षसम् मुख्य हस्तद्वये नैवा ज्ञानमुद्राक्ष पुस्तकं धारयन्तं हयग्रीवम् ध्याये दिष्टार्थसिद्धये ओंकारोद्गीधररूपाय रुज्ञजुसाममूर्तेये नमोस्तु देवदेवाय वाञ्छितार्थप्रदायिने अज्ञानतिमिरं चिन्धि ज्ञानं चासुप्रयच्छमे देहि मे देवदेवेशा हयशीर्षनमोऽस्तु ते भूतप्रेतपिशाचादीन् छिन्दिदेव जनार्दन ज्वरादीन्निखिलान् रोगान्नाशयासु रमापते दारिद्र्यं सकलं छिन्धि कुरु सौभाग्यभाजनं शत्रून्नाशय मे देवा हयशीर्षनमोऽस्तु ते मेधां प्रज्ञां बलं विद्यां सम्पदं पुत्रपौत्रकं देहि मे देवदेवेशा हयशीर्षनमोऽस्तु ते कार्कोटकमुखान् सर्पान् विषादीन् विलयं नय अमृतं कुरु मे देवा हयशीर्षनमोऽस्तु ते स्त्रीवस्यं जनवस्यं च राजवस्यं परात्परम् कुरुदेवाङ्गना बृन्दा सेव्यमानपदाम्बुजा हंसाय परमेशाय चन्द्रमण्डलवासिने नमो हयोत्तमाङ्गाय वाञ्छितार्धप्रदायिने ऋग्यजुःसामरूपाय ऋताय महते नमः ऋक्षेशबिन्दुमध्यस्थराजीवासनभाजिने वेदवेदान्तवेद्याय वेदाहरणकर्मणे सत्तासत्त्वमोहोमोहभेदिने ब्रह्मणे नमः प्रज्ञानदायिने नित्यं भजताम् भावितात्मनां प्रणवोद्गीधवपुषे प्रणतिं प्रतिपादये मन्दारकुन्दस्फटिकमहनीयोरुर्चसे मनीषाप्रददेवाय महास्विशिरसे नमः इति द्वादशमन्त्रेण नमस्कुर्या जनार्दनं प्रातः प्रसन्नवदनम् पूर्वाचार्याभिवन्दितम् इति द्वादशमन्त्रेण नमस्कुर्या जनार्दनं नमस्कुर्याज्जनार्दनम् प्रातःप्रसन्नवदनम् पूर्वाचार्याभिवन्दितम् इति श्री हयग्रीवपञ्जरम् सम्पूर्णम् स्वस्तिप्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण मही महीषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु मङ्गलं कोसलेन्द्राय महनीयगुणात्मने गुणात्मने चक्रवर्तितनूजाय सार्वभौमाय मङ्गलं कान्ताय कल्याणनिधये निधयेऽर्थ श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् ॐ शान्तिः शान्तिः शान्तिः